ओम श्री गणेशाय नमः। अथ श्री महागणपति कवच। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं शूरमहं प्रपद्ये। श्रीपार्वत्युवाच ओं मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर। इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्व दया सिन्धो कृपया मम शङ्कर। श्री ईश्वर उवाच शृणु देवि महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टि मेकभावः पितामहः। कवचस्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थ काम मोक्षार्थे विनियोगः प्रकीर्तितः। ओम अस्य श्री महागणपति कवच स्तोत्र महामंत्रस्य श्री महेश्वर ऋषिः विराट छन्दः श्री महागणपतिर्देवता श्री महागणपति प्रसाद सिद्ध्यर्थे धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ओम गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामंत्रो सर्वदेव नमस्कृतः। ओम श्रीं ह्रीं क्लीं मे च वंदनं ग्लौं गंगणपतये हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसुबीजाक्षरो मंत्रो वह्निजायात्मकस्तथा सर्वांगे मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिरि गणपति चैवावर वर वरद सर्वलोकं तथा पातु मूलाधारनियतं मे वशमानयस्वः। षड्विंशत्यक्षरो मंत्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतां। ह्रीं गं ह्रीं मं सर्वटङ्गं पातु श्रीमहागणपतये। वह्निजायात्मको मंत्रो द्वादशाक्षरसंयुतः राजद्वारे जले मध्ये शून्ये गेहे श्मशानके श्रीमहागणपतिः पातु सर्वशत्रुनिबर्हणः। ह्रीं गं श्रीं वशमानै द्वयेन समाद्यतः दशाक्षरो महामंत्रो सर्वकार्येषु रक्षतु। गं क्षिप्रप्रसादनाय नमोऽन्तश्च महामनुः दशाक्षरो मंत्रराजो दशदिक्षु सदावतु। हुं वक्रतुण्डाय नमः पातु मां दुर्गमेषु च हुं वक्रतुण्डाय हुं च पातु मे नृहमेधयोः। ओं ग्रं नमः पातु नित्यं वेदवर्णात्मको मनुः सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमाशोषमालभेत्। सकृद्वायस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यन्ति न संशयः। रामोऽपि कवचं धृत्वा जघानाशो निशाचरान् धृत्वा तु कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रो मरावतीं लब्ध्वा पठनात् कवचस्य तु देवनामाधिपत्यमुवै तथा वाप महेश्वरी। सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारं तनुते रुद्रो प्यहमेव न संशयः। भजेद्विलिरूप कवचं धारयेद्भक्तितः परं यं यं चिन्तयते लोके तं तं प्राप्नोति सर्वदा। गन्धर्वो गायते धीरः
सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगी योगपतिर्यथा न देयं परशिष्येभ्यो देयं शिष्येभ्य एव च अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च यो ददाति निषिद्भ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशी पुत्रायुः कीर्तिसम्पदः शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्यत कवचं शीघ्रसिद्धिप्रदं भवेत् एतत् कवचमज्ञात्वा यो जपेच्च गणाधिपं दारिद्र्यं परमं लब्ध्वा सोचिरान् मृत्युमाप्नुयात् ज्ञात्वा तु कवचं यो वै जपेत् भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठे नित्यं नियन्त्रितः सर्वान् कामान् समासाद्य गणेशस्य प्रियो भवे। श्रीमहामृत्युञ्जय कवचं श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुरुमाकुरुमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः सलिलेपाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य निविद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन। श्रीपितृस्तोत्रम् गुरोन्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः
पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता तस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशित्वोत्तवीजवत पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यतनात्तु पितरं यस्तु कियत् पुण्यं चकारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टावपितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परादक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नान तपो होम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं शूरमहं प्रपद्ये श्रीपार्वत्युवाच ॐ मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्व दया सिन्धो कृपया मम शङ्कर श्री ईश्वर उवाच शृणु देवि महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टि मेकभावः पितामहः कवचस्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः धर्मार्थकाममोक्ष्यार्थे विनियोगः प्रकीर्तितः ॐ अस्य श्रीमहागणपतिकवचस्तोत्रमहामन्त्रस्य श्रीमहेश्वर ऋषिः विराट छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रसाद सिद्ध्यर्थे धर्मार्थकाममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः ॐ गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामन्त्रो
सर्वदेव नमस्कृतः। ॐ श्रीं ह्रीं क्लीं मे च वन्दनं ग्लौं गङ्गणपतये हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसुबीजाक्षरो मन्त्रो वह्निजायात्मकस्तथा सर्वाङ्गे मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिरि गणपति चैवावर वर वरद सर्वलोकं तथा पातु मूलाधारनियतं मे वशमानयस्वः। षड्विंशत्यक्षरो मन्त्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतां। ह्रीं गं ह्रीं मं सर्वटङ्गं पातु श्रीमहागणपतये। वह्निजायात्मको मन्त्रो द्वादशाक्षरसंयुतः राजद्वारे जले मध्ये शून्ये गेहे श्मशानके श्रीमहागणपतिः पातु सर्वशत्रुनिबर्हणः। ह्रीं गं श्रीं वशमानै द्वयेन समाद्यतः दशाक्षरो महामन्त्रो सर्वकार्येषु रक्षतु। गं क्षिप्रप्रसादनाय नमोऽन्तश्च महामनुः दशाक्षरो मन्त्रराजो दशदिक्षु सदावतु। ॐ वक्रतुण्डाय नमः पातु मां दुर्गमेषु च। ॐ वक्रतुण्डाय हुं च पातु मे नृहमेधयोः। ॐ ग्रं नमः पातु नित्यं वेदवर्णात्मको मनुः सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमाशोषमालभेत्। सकृद्वायस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यन्ति न संशयः। रामोऽपि कवचं धृत्वा जघानाशो निशाचरान् धृत्वा तु कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रो मरावतीं लब्ध्वा पठनात् कवचस्य तु देवनामाधिपत्यमुवै तथा वाप महेश्वरी। सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारं तनुते रुद्रो प्यहमेव न संशयः। भजेद्विलिरूप कवचं धारयेद्भक्तितः परं यं यं चिन्तयते लोके तं तं प्राप्नोति सर्वदा। गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगी योगपतिर्यथा। न देयं परशिष्येभ्यो देयं शिष्येभ्य एव च। अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च। यो ददाति निषिद्भ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशी पुत्रायुः कीर्तिसम्पदः। शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने। ददाति चेद्यत् कवचं शीघ्रसिद्धिप्रदं भवेत्। एतत् कवचमज्ञात्वा यो जपेच्च गणाधिपं दारिद्र्यं परमं लब्ध्वा सोचिरान् मृत्युमाप्नुयात्। ज्ञात्वा तु कवचं यो वै जपेत् भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठे नित्यं नियन्त्रितः। सर्वान् कामान् समासाद्य गणेशस्य प्रियो भवेत्। श्रीमहामृत्युञ्जय कवचं श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदं। मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान्
मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुरुमाकुरुमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः सलिलेपाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य निविद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन श्रीपितृस्तोत्रम् गुरोन्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता तस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशित्वोत्तवीजवत पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यतनात्तु पितरं यस्तु कियत् पुण्यं चकारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टावपितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परादक्षमिणे सुखाय सुखदाय च
दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नान तपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं शूरमहं प्रपद्ये। श्रीपार्वत्युवाच ॐ मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर। इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्व दया सिन्धो कृपया मम शङ्कर। श्री ईश्वर उवाच शृणु देवि महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिमेकभावः पितामहः। कवचस्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थ काम मोक्षार्थे विनियोगः प्रकीर्तितः। ॐ अस्य श्री महागणपति कवच स्तोत्र महामन्त्रस्य श्री महेश्वर ऋषिः विराट छन्दः श्री महागणपतिर्देवता श्री महागणपति प्रसाद सिद्ध्यर्थे धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ओम गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामन्त्रो सर्वदेव नमस्कृतः। ओम श्रीं ह्रीं क्लीं मे च वन्दनं ग्लौं गङ्गणपतये हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसुबीजाक्षरो मन्त्रो वह्निजायात्मकस्तथा सर्वांगे मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिरि गणपति चैवावर वर वरद सर्वलोकं तथा पातु मूलाधारनियतं मे वशमानयस्वः। षड्विंशत्यक्षरो मन्त्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतां। ह्रीं गं ह्रीं मं सर्वटङ्गं पातु श्रीमहागणपतये। वह्निजायात्मको मन्त्रो द्वादशाक्षरसंयुतः राजद्वारे जले मध्ये शून्ये गेहे श्मशानके श्रीमहागणपतिः पातु सर्वशत्रुनिबर्हणः। ह्रीं गं श्रीं वशमानै द्वयेन समाद्यतः दशाक्षरो महामन्त्रो सर्वकार्येषु रक्षतु। गं क्षिप्रप्रसादनाय नमोऽन्तश्च महामनुः दशाक्षरो मन्त्रराजो दशदिक्षु सदावतु। ॐ वक्रतुण्डाय नमः पातु मां दुर्गमेषु च। ॐ वक्रतुण्डाय हुं च पातु मे नृहमेधयोः। ॐ ग्रं नमः पातु नित्यं वेदवर्णात्मको मनुः सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमाशोषमालभेत्। सकृद्वायस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा
देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यन्ति न संशयः। रामोऽपि कवचं धृत्वा जघानाशो निशाचरान् धृत्वा तु कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रो मरावतीं लब्ध्वा पठनात् कवचस्य तु देवनामाधिपत्यं वै तथा वाप महेश्वरी। सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारं तनुते रुद्रो प्यहमेव न संशयः। भजेद्विलिरूप कवचं धारयेद्भक्तितः परं यं यं चिन्तयते लोके तं तं प्राप्नोति सर्वदा। गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगी योगपतिर्यथा। न देयं परशिष्येभ्यो देयं शिष्येभ्य एव च अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च यो ददाति निषिद्भ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशी पुत्रायुः कीर्तिसम्पदः। शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने। ददाति चेद्यत कवचं शीघ्रसिद्धिप्रदं भवेत्। एतत् कवचमज्ञात्वा यो जपेच्च गणाधिपं दारिद्र्यं परमं लब्ध्वा सोचिरान् मृत्युमाप्नुयात्। ज्ञात्वा तु कवचं यो वै जपेत् भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठे नित्यं नियन्त्रितः। सर्वान् कामान् समासाद्य गणेशस्य प्रियो भवेत्। श्रीमहामृत्युञ्जय कवचं श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदम्। मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः। देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे। सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं। नाभिबुरुमाकुरुमिव पातु मां पार्वतीपतिः। वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः। मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः। मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शम्भुः सर्वापद्विनिवारणः। वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः। कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतु। ईशानः सलिलेपाय दघोरः पातु कानने। अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः। गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु। इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं। त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य निविद्यते। लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत्
तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन श्रीपितृस्तोत्र गुरोन्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता तस्य क्वचित् दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशित्युत्तवीजवत पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यतनात्तु पितरं यस्तु कियत् पुण्यं चकारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टावपितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परादक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नान तपो होम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं शूरमहं प्रपद्ये श्रीपार्वत्युवाच ॐ मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्व दया सिन्धो कृपया मम शङ्कर श्री ईश्वर उवाच शृणु देवि महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति विष्णुना कथितं पुण्यं
कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टि मेकभावः पितामहः कवचस्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः धर्मार्थकाममोक्ष्यार्थे विनियोगः प्रकीर्तितः। ओम अस्य श्री महागणपति कवच स्तोत्र महामंत्रस्य श्री महेश्वर ऋषिः विराट छन्दः श्री महागणपतिर्देवता श्री महागणपति प्रसाद सिद्ध्यर्थे धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ओम गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामंत्रो सर्वदेव नमस्कृतः। ओम श्रीं ह्रीं क्लीं मे च वंदनं ग्लौं गंगणपतये हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसुबीजाक्षरो मंत्रो वह्निजायात्मकस्तथा सर्वांगे मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिरि गणपति चैवावर वर वरद सर्वलोकं तथा पातु मूलाधारनियतं मे वशमानयस्वः। षड्विंशत्यक्षरो मंत्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतां। ह्रीं गं ह्रीं मं सर्वटङ्गं पातु श्रीमहागणपतये वह्निजायात्मको मंत्रो द्वादशाक्षर संयुतः राजद्वारे जले मध्ये शून्ये गेहे श्मशानके श्री महागणपतिः पातु सर्वशत्रुनिबर्हणः। ह्रीं गं श्रीं वशमानै द्वयेन समाद्यतः दशाक्षरो महामंत्रो सर्वकार्येषु रक्षतु। गं क्षिप्रप्रसादनाय नमोऽन्तश्च महामनुः दशाक्षरो मंत्रराजो दशदिक्षु सदावतु। ॐ वक्रतुण्डाय नमः पातु मां दुर्गमेषु च ॐ वक्रतुण्डाय हुं च पातु मे नृहमेधयोः। ॐ ग्रं नमः पातु नित्यं वेदवर्णात्मको मनुः सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमाशोषमालभेत्। सकृद्वायस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यन्ति न संशयः। रामोऽपि कवचं धृत्वा जघानाशो निशाचरान् धृत्वा तु कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रो मरावतीं लब्ध्वा पठनात् कवचस्य तु देवनामाधिपत्यं वै तथा वाप महेश्वरी। सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारं तनुते रुद्रो प्यहमेव न संशयः। भजेद्विलिरूप कवचं धारयेद्भक्तितः परं यं यं चिन्तयते लोके तं तं प्राप्नोति सर्वदा। गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगी योगपतिर्यथा। न देयं परशिष्येभ्यो देयं शिष्येभ्य एव च अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च यो ददाति निषिद्भ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशी पुत्रायुः कीर्तिसम्पदः। शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने। ददाति चेद्यत कवचं शीघ्रसिद्धिप्रदं भवेत्। एतत् कवचमज्ञात्वा यो जपेच्च गणाधिपं दारिद्र्यं परमं लब्ध्वा सोचिरान् मृत्युमाप्नुयात्।
ज्ञात्वा तु कवचं यो वै जपेत् भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठे नित्यं नियन्त्रितः सर्वान् कामान् समासाद्य गणेशस्य प्रियो भवे। श्रीमहामृत्युञ्जय कवचं श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि कवचं सर्वसिद्धिदम् मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुरुमाकुरुमिव पातु मां पार्वतीपतिः वन्दनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः सलिलेपाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य निविद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयतनेन न प्रकाश्यं कदाचन। श्रीपितृस्तोत्रम् गुरोन्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता तस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धशित्वत्तवीजवत पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः
तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यतनात्तु पितरं यस्तु कियत् पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टावपितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदा परादक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपो होम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति।